रद नारायणस्तोत्र पद्मासनाय मणिकुण्डलशोभिताय भास्वज्जटामुकुटमण्डितमस्तकाय लक्ष्मीवराय जनपालन तत्पराय नारायणाय बदरीपतये नमोस्तु ध्यानस्थिताय सरसिरुहलोचनाय विद्युत्प्रभायुतपयोधरसन्निभाय मन्दस्मितेन्दुवदनाय चतुर्भुजाय नारायणाय बदरीपतये नमोऽस्तु सर्वाय तापशमनाय नतप्रियाय भव्याय भूतजनकाय सुरोत्तमाय शर्वाय सर्वदमनाय मनोहराय नारायणाय बदरीपतये नमोस्तु व्यासोद्धवादिवरदाय दयामयाय ब्रह्मात्मजप्रमुखसन्मुनिसंस्तुताय श्रीशङ्करेण मुनिराहितविग्रहाय नारायणाय बदरीपतये नमोस्तु लक्ष्मीसुपर्णधनदार्जुनसेविताय सूर्याचिताय वन्दिताय भक्तार्चिषे नरसखाय सुखप्रदाय नारायणाय बदरीपतये नमोऽस्तु नन्दप्रियाय कपिलाय सनातनाय दक्षाय नैकसुखदाय गदाग्रजाय श्रीविठ्ठलाय हिमशैलवरे स्थिताय नारायणाय बदरीपतये नमोस्तु गोविन्दमाधव मुकुन्दनितान्तकान्त नामप्रियाय सुलभाय कृपाघनाय सत्याय भक्तहितबोधपरायणाय नारायणाय बदरीपतये नमोस्तु नित्याय सर्वगतये जगदीश्वराय मूर्ताय यज्ञपतये निरुपाधिकाय देवाय वेदमतये मितविक्रमाय नारायणाय बदरीपतये नमोस्तु गोपाय वीरविजयाय धराधराय बीजाय सुव्रतकराय महाधनाय ईज्याय लोकगुरवे गरुणध्वजाय नारायणाय बदरीपतये नमोस्तु कोदकी दर दिव्यायुधा प्रहरणाय महाक्रमाय त्रैलोक्यमङ्गलकराय रमेश्वराय नारायणाय बदरीपतये नमोस्तु रामाय सत्यतरधर्मविदुत्तमाय प्राणाय बुद्धिकरणाय सुभेक्षणाय शुद्धात्मनेकरणकार्य कृते व्ययाय नारायणाय बदरीपतये नमोऽस्तु प्रेम्णा स्वभक्तजनवाञ्छितपूरणाय सन्दर्शितात्मवपुषे न त वत्सलाय प्रसन्न स्निग्धप्रसन्नहसिताय हितोत्तमाय नारायणाय बदरीपतये नमोस्तु स्पर्शेन मृदुनाकर नीरजस्य संवर्धकाय चरणानतभाग्यराशेः सञ्जीवकाय जनकाय च पालकाय नारायणाय बदरीपतये नमोस्तु तेजोमयाय करुणामृतसागराय निष्कारणाय वरदाय च निस्तुलाय कल्पद्रुमाय सुखदाय निरामयाय नारायणाय बदरीपतये नमोऽस्तु भोः पाहि पाहि भगवन् शरणागतं मां बुद्धिं स्थिरां कुरु मनः प्रसन्नम् नित्यं मदीयरसनाग्रसराङ्गणेस्मिन् नारायणाय बदरीपतये नमोस्तु पदमासनाय मणिकुण्डलशोभिताय भास्वज्जटामुकुटमण्डितमस्तकाय लक्ष्मीवराय जनपालन तत्पराय नारायणाय बदरीपतये नमोस्तु ध्यानस्थिताय सरसीरुहलोचनाय विद्युत्प्रभायुतपयोधरसन्निभाय मन्दस्मितेन्दुवदनाय चतुर्भुजाय नारायणाय बदरीपतये नमोऽस्तु सर्वाय तापशमनाय नतप्रियाय भव्याय भूतजनकाय सुरोत्तमाय शर्वाय सर्वदमनाय मनोहराय नारायणाय बदरीपतये नमोस्तु व्यासोद्धवादिवरदाय दयामयाय ब्रह्मात्मजप्रमुखसन्मुनिसंस्तुताय श्रीशङ्करेण मुनिराहितविग्रहाय नारायणाय बदरीपतये नमोस्तु लक्ष्मीसुपर्णधनदार्जुनसेविताय सूर्याचिताय मरुतात्मजवन्दिताय भक्तार्चिषे नरसखाय सुखप्रदाय नारायणाय बदरीपतये नमोऽस्तु नन्दप्रियाय कपिलाय सनातनाय दक्षाय नैकसुखदाय गदाग्रजाय श्रीविठ्ठलाय हिमशैलवरे स्थिताय नारायणाय बदरीपतये नमोस्तु गोविन्दमाधव मुकुन्दनितान्तकान्त नामप्रियाय सुलभाय कृपाघनाय सत्याय भक्तहितबोधपरायणाय नारायणाय बदरीपतये नमोस्तु नित्याय सर्वगतये जगदीश्वराय मूर्ताय यज्ञपतये निरुपाधिकाय देवाय वेदमतये मितविक्रमाय नारायणाय बदरीपतये नमोस्तु गोपाय वीरविजयाय धराधराय बीजाय सुव्रतकराय महाधनाय ईज्याय लोकगुरवे गरुणध्वजाय नारायणाय बदरीपतये नमोस्तु कौमोदकी दर दिव्यायुधा प्रहरणाय महाक्रमाय त्रैलोक्यमङ्गलकराय रमेश्वराय नारायणाय बदरीपतये नमोस्तु रामाय सत्यतरधर्मविदुत्तमाय प्राणाय बुद्धिकरणाय सुभेक्षणाय शुद्धात्मनेकरणकार्य कृते व्ययाय नारायणाय बदरीपतये नमोऽस्तु प्रेम्णा स्वभक्तजनवाञ्छितपूरणाय सन्दर्शितात्मवपुषे न तव वत्सलाय स्निग्धप्रसन्नहसिताय हितोत्तमाय नारायणाय बदरीपतये नमोस्तु स्पर्शेन दिव्यमृदुना करनीरजस्य संवर्धकाय चरणानतभाग्यराशेः सञ्जीवकाय जनकाय च पालकाय नारायणाय बदरीपतये नमोस्तु तेजोमयाय करुणामृतसागराय निष्कारणाय वरदाय च निस्तुलाय कल्पद्रुमाय सुखदाय निरामयाय नारायणाय बदरीपतये नमोऽस्तु भोः पाहि पाहि भगवन् शरणागतं मां बुद्धिं स्थिरां कुरु मनः प्रसन्नम् नित्यं मदीयरसनाग्रसराङ्गणेस्मिन् नारायणाय बदरीपतये नमोस्तु पदमासनाय मणिकुण्डलशोभिताय भास्वज्जटामुकुटमण्डितमस्तकाय लक्ष्मीवराय जनपालन तत्पराय नारायणाय बदरीपतये नमोस्तु ध्यानस्थिताय सरसिरुहलोचनाय विद्युत्प्रभायुतपयोधरसन्निभाय मन्दस्मितेन्दुवदनाय चतुर्भुजाय नारायणाय बदरीपतये नमोऽस्तु सर्वाय तापशमनाय नतप्रियाय भव्याय भूतजनकाय सुरोत्तमाय शर्वाय सर्वदमनाय मनोहराय नारायणाय बदरीपतये नमोस्तु व्यासोद्धवादिवरदाय दयामयाय ब्रह्मात्मजप्रमुखसन्मुनिसंस्तुताय श्रीशङ्करेण मुनिराहितविग्रहाय नारायणाय बदरीपतये नमोस्तु लक्ष्मी सुपर्णधनदार्जुनसेविताय सूर्याचिताय मरुतात्मजवन्दिताय भक्तार्चिसे नरसखाय सुखप्रदाय नारायणाय बदरीपतये नमोऽस्तु नन्दप्रियाय कपिलाय सनातनाय दक्षाय नैकसुखदाय गदाग्रजाय श्रीविठ्ठलाय हिमशैलवरे स्थिताय नारायणाय बदरीपतये नमोस्तु गोविन्दमाधव नाम नामप्रियाय सुलभाय कृपाघनाय सत्याय भक्तहितबोधपरायणाय नारायणाय बदरीपतये नमोस्तु नित्याय सर्वगतये जगदीश्वराय मूर्ताय यज्ञपतये निरुपाधिकाय देवाय वेदमतये मितविक्रमाय नारायणाय बदरीपतये नमोऽस्तु गोपाय वीरविजयाय धराधराय बीजाय सुव्रतकराय महाधनाय ईज्याय लोकगुरवे गरुडध्वजाय नारायणाय बदरीपतये नमोस्तु कौमोदकी दर सुदर्शननन्दकादि दिव्यायुधा प्रहरणाय महाक्रमाय त्रैलोक्यमङ्गलकराय रमेश्वराय नारायणाय बदरीपतये नमोस्तु रामाय सत्यतरधर्मविदुत्तमाय प्राणाय बुद्धिकरणाय शुभेक्षणाय शुद्धात्मनेकरणकार्यकृते व्ययाय नारायणाय बदरीपतये नमोऽस्तु प्रेम्णा स्वभक्तजनवाञ्छितपूरणाय सन्दर्शितात्मवपुषे न तव वत्सलाय स्निग्धप्रसन्नहसिताय हितोत्तमाय नारायणाय बदरीपतये नमोस्तु स्पर्शेन दिव्यमृदुना करनीरजस्य संवर्धकाय चरणानतभाग्यराशेः सञ्जीवकाय जनकाय च पालकाय नारायणाय बदरीपतये नमोस्तु तेजोमयाय करुणामृतसागराय निष्कारणाय वरदाय च निस्तुलाय कल्पद्रुमाय सुखदाय निरामयाय नारायणाय बदरीपतये नमोऽस्तु भोः पाहि पाहि भगवन् शरणागतं मां बुद्धिं स्थिरां कुरु मनः मनःप्रसन्नम् नित्यं मदीयरसनाग्रसराङ्गणेस्मिन् नारायणाय बदरीपतये नमोस्तु पदमासनाय मणिकुण्डलशोभिताय भास्वज्जटामुकुटमण्डितमस्तकाय लक्ष्मीवराय जनपालन तत्पराय नारायणाय बदरीपतये नमोस्तु ध्यानस्थिताय सरसिरुहलोचनाय विद्युत्प्रभायुतपयोधरसन्निभाय मन्दस्मितेन्दुवदनाय चतुर्भुजाय नारायणाय बदरीपतये नमोऽस्तु सर्वाय तापशमनाय नतप्रियाय भव्याय भूतजनकाय सुरोत्तमाय शर्वाय सर्वदमनाय मनोहराय नारायणाय बदरीपतये नमोस्तु व्यासोद्धवादिवरदाय दयामयाय ब्रह्मात्मजप्रमुखसन्मुनिसंस्तुताय श्रीशङ्करेण मुनिराहितविग्रहाय नारायणाय बदरीपतये नमोस्तु लक्ष्मी सुपर्णधनदार्जुनसेविताय सूर्याचिताय मरुतात्मजवन्दिताय भक्तार्चिषे नरसखाय सुखप्रदाय नारायणाय बदरीपतये नमोऽस्तु नन्दप्रियाय कपिलाय सनातनाय दक्षाय नैकसुखदाय गदाग्रजाय श्रीविठ्ठलाय हिमशैलवरे स्थिताय नारायणाय बदरीपतये नमोस्तु गोविन्दमाधव मुकुन्दनितान्तकान्त नामप्रियाय सुलभाय कृपाघनाय सत्याय भक्तहितबोधपरायणाय नारायणाय बदरीपतये नमोस्तु नित्याय सर्वगतये जगदीश्वराय मूर्ताय यज्ञपतये निरुपाधिकाय देवाय वेदमतये मितविक्रमाय नारायणाय बदरीपतये नमोस्तु गोपाय वीरविजयाय धराधराय बीजाय सुव्रतकराय महाधनाय ईज्याय लोकगुरवे गरुणध्वजाय नारायणाय बदरीपतये नमोस्तु कोदकी दर सुदर्शननन्दकादि प्रहरणाय महाक्रमाय त्रैलोक्यमङ्गलकराय रमेश्वराय नारायणाय बदरीपतये नमोस्तु रामाय सत्यतरधर्मविदुत्तमाय प्राणाय बुद्धिकरणाय शुभेक्षणाय शुद्धात्मनेकरणकार्य कृते व्ययाय नारायणाय बदरीपतये नमोऽस्तु प्रेम्णा स्वभक्तजनवाञ्छितपूरणाय सन्दर्शितात्मवपुषे न त वत्सलाय स्निग्धप्रसन्नहसिताय हितोत्तमाय नारायणाय बदरीपतये नमोस्तु स्पर्शेन दिव्यमृदुना करनीरजस्य संवर्धकाय चरणानतभाग्यराशेः सञ्जीवकाय जनकाय च पालकाय नारायणाय बदरीपतये नमोस्तु तेजोमयाय करुणामृतसागराय निष्कारणाय वरदाय च निस्तुलाय कल्पद्रुमाय सुखदाय निरामयाय नारायणाय बदरीपतये नमोऽस्तु गोः पाहि पाहि भगवन् शरणागतं मां बुद्धिं स्थिरां कुरु मनः प्रसन्नम् नित्यं मदीयरसनाग्रसराङ्गणेस्मिन् नारायणाय बदरीपतये नमोस्तु पद्मासनाय मणिकुण्डलशोभिताय भास्वज्जटामुकुटमण्डितमस्तकाय लक्ष्मीवराय जनपालन तत्पराय नारायणाय बदरीपतये नमोस्तु ध्यानस्थिताय सरसीरुहलोचनाय विद्युत्प्रभायुतपयोधरसन्निभाय मन्दस्मितेन्दुवदनाय चतुर्भुजाय नारायणाय बदरीपतये नमोऽस्तु सर्वाय तापशमनाय नतप्रियाय भव्याय भूतजनकाय सुरोत्तमाय शर्वाय सर्वदमनाय मनोहराय नारायणाय बदरीपतये नमोस्तु व्यासोद्धवादिवरदाय दयामयाय ब्रह्मात्मज ब्रह्मात्मजप्रमुखसन्मुनिसंस्तुताय श्रीशङ्करेण मुनिराहितविग्रहाय नारायणाय बदरीपतये नमोस्तु लक्ष्मीसुपर्णधनदार्जुनसेविताय सूर्याचिताय मरुतात्मजवन्दिताय भक्तार्चिषे नरसखाय सुखप्रदाय नारायणाय बदरीपतये नमोऽस्तु नन्दप्रियाय कपिलाय सनातनाय दक्षाय नैकसुखदाय गदाग्रजाय श्रीविठ्ठलाय हिमशैलवरे स्थिताय नारायणाय बदरीपतये नमोस्तु गोविन्दमाधव मुकुन्दनितान्तकान्त नामप्रियाय सुलभाय कृपाघनाय सत्याय भक्तहितबोधपरायणाय नारायणाय बदरीपतये नमोस्तु नित्याय सर्वगतये जगदीश्वराय मूर्ताय यज्ञपतये निरुपाधिकाय देवाय वेदमतये मितविक्रमाय नारायणाय बदरीपतये नमोऽस्तु गोपाय वीरविजयाय धराधराय बीजाय सुव्रतकराय महाधनाय ईज्याय लोकगुरवे गरुणध्वजाय नारायणाय बदरीपतये नमोस्तु कौमोदकीदर दिव्यायुधा प्रहरणाय महाक्रमाय त्रैलोक्यमङ्गलकराय रमेश्वराय नारायणाय बदरीपतये नमोस्तु रामाय सत्यतरधर्मविदुत्तमाय प्राणाय बुद्धिकरणाय सुभेक्षणाय शुद्धात्मनेकरणकार्य कृते व्ययाय नारायणाय बदरीपतये नमोऽस्तु प्रेम्णा स्वभक्तजनवाञ्छितपूरणाय सन्दर्शितात्मवपुषे न तव वत्सलाय स्निग्धप्रसन्नहसिताय हितोत्तमाय नारायणाय बदरीपतये नमोस्तु स्पर्शेन मृदुनाकर नीरजस्य संवर्धकाय चरणानतभाग्यराशेः सञ्जीवकाय जनकाय च पालकाय नारायणाय बदरीपतये नमोस्तु तेजोमयाय करुणामृतसागराय निष्कारणाय वरदाय च निस्तुलाय कल्पद्रुमाय सुखदाय निरामयाय नारायणाय बदरीपतये नमोऽस्तु भोः पाहि पाहि भगवन् शरणागतं मां बुद्धिं स्थिरां कुरु मनः मनःप्रसन्नम् नित्यं मदीयरसनाग्रसराङ्गणेऽस्मिन् नारायणाय बदरीपतये नमोऽस्तु